अग्निर्द्विहोता सभर्ता समे ददातु प्रजां पशून् पुष्टियशः भर्ता च मे भूयात् पृथिवीत्रिहोता सप्रदिष्ठा समे ददातु प्रजां पशून् पुष्टियशः प्रतिष्ठा च मे भूयात् अन्तरिक्षं चतुर्होता सविष्ठाः समे ददातु प्रजां पशून् पुष्टियशः विष्ठाश्च मे भूयात् वायुः पञ्चहोता सप्राणः समे ददातु प्रजां पशून् पुष्टियशः प्राणश्च मे भूयात् चन्द्रमा षड्होता सऋतून् कल्पयाति समे ददातु प्रजां पशून् पुष्टियशः ऋतवश्च मे कल्पन्ताम् अन्नगुं सप्तहोता सप्राणस्य प्राणः समे ददातु प्रजां पशून् पुष्टियशः प्राणस्य च मे प्राणो भूयात् जौरष्टहोता सोनाधृष्यः समे ददातु प्रजां पशून् पुष्टियशः अनाधृष्यश्च भूयासम् आदित्यो नवहोता सतेजस्वी समे ददा प्रजा पशून् पुष्टियशः तेजस्वी च भूयासम् प्रजापतिर्दशहोता स इदगम् सर्वम् समे ददातु प्रजां पशून् पुष्टियशः सर्वम् च मे भूयात् शतमानम् भवति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति हरिः ओम्।